श्री गुरुभ्यो नमः। ओम नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम्। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वेभ्यः नमस्काराः। विशिष्य गंगानाथ झा परिसरस्य निदेशकाः त्रिपाठी महाभागाः तेभ्यः आदौ प्रणामान् समर्प्य ये च अत्र भागग्राहिणः सन्ति विद्यावारिधि कल्पाः तेभ्यः सर्वेभ्यः अस्मिन् उपक्रमे मत्पक्षतः स्वागतं व्याहृत्य मीमांसा न्यायानाम् उपादेयता इति इमं विषयम् आश्रित्य यथामति यथाकालं विषयं प्रस्तोतुम् उत्सहे। अस्माभिर्ज्ञायते मीमांसाशास्त्रं न्यायसाहस्री इति पदेनापि पूर्वम् अभिधीयते स्म इति। इदं नामधेयं किमर्थम् इति विचार्यमाणे महर्षिणा परमकारुणिकेन जैमिनिना प्रणीतम् इदं दर्शनं सहस्र अधिकरणात्मकम् इति प्रसिद्धम्। प्रत्येकमपि अधिकरणम् एकेन द्वाभ्यां बहुभिर्वा न्यायैः उपनिबद्धं भवति। तादृशन्यायाः अत्र किमर्थम् उपस्थापिताः? शास्त्रार्थचिन्तनरतानाम् एतादृश न्यायोपस्थापनेन किं विशिष्टं प्रयोजनं भवति? शास्त्रार्थचिन्तने न्यायानां का उपादेयता? कीदृशः न्यायानां सञ्चारः क्रमः इति अस्माभिः विचार्यमाणे अस्ति न्यायानां महती उपादेयता। न्यायः इत्यस्य कः अर्थः अथवा न्यायः इति पदं कस्मिन् अर्थे प्रसिद्धं, कस्मिन् अर्थे प्रयुज्यते, कुत्र कुत्र तस्य शब्दस्य सञ्चारः इति यदि आदौ विचारयामः। अद्य तु न्यायः इत्युक्ते न्यायशास्त्रम् इति आदौ बुद्धिपथम् अधिरोहति अयं शब्दः। भवतु नाम प्रसिद्धिर्भवतु, तथापि अन्यत्रापि न्यायशब्दस्य प्रसिद्धिः व्यवहारश्च वर्तते। कः न्यायः, न्यायपदार्थः कः इति विचार्यमाणे प्रमाणैः अर्थपरीक्षणं न्यायः इति परिभाषा कोशेषु अवलोक्यते। प्रमाणैः अर्थपरीक्षणं न्यायः। अर्थपरीक्षणं नाम पदार्थपरीक्षणम् इत्यर्थः। तर्हि तादृशपरीक्षणेन कीदृशः निष्कर्षः जायते इति यदि विचिन्त्यते, शास्त्रीयाः विषयाः अत्यन्तं गहनाः भवन्ति। सकृद् अवलोकनेन तेषां बोधः कदाचित् नैव भवितुमर्हति। तो हि तादृशाः एव विषयाः शास्त्रेषु प्रतिपाद्यन्ते, ये च विषयाः अत्यन्तं गभीराः। स एव विषयः कदाचित् लौकिकेन दृष्टान्तेन
लौकिकेन न्यायेन यदि निरूप्यते तदानीं सरलतया तस्य गभीरस्यापि विषयस्य अवगमनं भवति इत्यत्र न्यायः अस्माभिः प्रयुज्यते। नीयते प्राप्यते विवक्षितार्थसिद्धिः अनेन इति न्यायः इत्यपि न्यायपदार्थः व्युत्पाद्यते। नीयते प्राप्यते विवक्षितार्थसिद्धिः अनेन, तस्मात् किं भवति, यश्च विषयः सुस्पष्टतया अस्माभिः ज्ञातव्यः, यश्च विषयः निर्दिष्टं निर्दुष्टं भावम् आतनोति, येन उपायेन तादृशः भावः अस्माभिः अधिगन्तुं शक्यते उपस्थितस्य विषयस्य, तदानीम् इमे न्यायाः यदि प्रयुज्यन्ते तर्हि विषयस्य अवगमः सौकर्येण भवति। तदर्थं न्यायाः उपयुज्यन्ते शास्त्रकारैः। तदनु परमकारुणिकः जैमिनिमहर्षिः धर्माधर्मविवेकाय प्रवृत्तः सन् बह्वर्थगर्भिताम् इमां पूज्यां प्राचीमीमांसाम् उपत्रिसहस्रैः सूत्रैः रचयामास। एतेषां सूत्राणाम् अधिकरणरूपेण उपस्थापनम् अथवा विषयस्य चर्चा क्रियते ग्रन्थेषु। विशिष्य अत्र अधिकरणानि निरूप्यन्ते। एकैकोऽपि विषयः अधिकरणद्वारा अत्र उपस्थाप्यते। अत्र अधिकरणमिति किञ्चित् एतत् शास्त्रस्य पारिभाषिकं पदम्। व्याकरणे यथा प्रसिद्धम् आधारोऽधिकरणमिति सचार्थस्तु प्रसिद्धः, परन्तु अत्र पञ्चावयवयुक्तम् अंगी अथ युक्तः अंगी अधिकरणम् इत्युच्यते। विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं संगतिश्चेति पंचांगं शास्त्रेऽधिकरणं विदुः इति अधिकरणस्य लक्षणम्। एतादृशम् अधिकरणं पञ्चभिः अंगैः अत्र व्युत्पाद्यते। विषयः, संशयः, पूर्वपक्षः, सिद्धान्तः, संगतिः इति। तेन किं भवति, यः विषयः प्रतिपाद्यः सः विषयः सुस्पष्टं निरूपितो भवति। एतादृश अधिकरणनिरूपणं किमर्थं क्रियते इति चेत् अत्र प्रत्येकमपि अधिकरणम् एकं वेदवाक्यम् आश्रित्य वेदवाक्यार्थविचाराय प्रवर्तते अधिकरणम्। सर्वत्रापि अधिकरणेषु विषयः वेदवाक्यमेव भवति। तेषां वेदवाक्यानां तात्पर्यनिर्णयः अनेन शास्त्रेण क्रियते। तस्मात् शास्त्रान्तरापेक्षस्य अस्य शास्त्रस्य वैशिष्ट्यम् इदमेव भवति, अनुष्ठानोपयोगितया यः विषयः वेदवाक्यार्थः अपेक्षितः तादृश वेदवाक्यार्थ तात्पर्यविषयीभूतः निष्कृष्टः अर्थः अनेन शास्त्रेण प्रतिपाद्यते इति शास्त्रस्यास्य वैलक्षण्यम्। एतावता अन्येन शास्त्रेण शास्त्रान्तरेण सह अस्य सम्बन्धः नास्ति इति न। मीमांसाख्ये तु विद्येयं बहुविद्यान्तराश्रिता इति कथयतां भट्टपादानाम् अयम् आशयः। इतरैः शास्त्रैः यो यः विषयः प्रतिपाद्यते सः विषयः अवश्यम् अस्माभिः आद्रियते। कदा? असति विरोधे।
यदा विरोधः नास्ति तदानीम् अस्माभिः शास्त्रान्तरीयः विषयस्तु अवश्यं स्वीक्रियते। सति विरोधे तत्र तु अवश्यम् अस्माकं किञ्चित् वैलक्षण्यं विशेषः प्रतिपाद्यते इति। तदनु शास्त्रेऽस्मिन् प्रत्येकम् अपि अधिकरणम् एकेन अथवा बहुभिर्वा न्यायैः उपपाद्यन्ते। तर्हि एते न्यायाः कथं शास्त्रेषु सञ्चरन्ति? न्यायानां सञ्चारः क्रमः कः? के न्यायाः प्रसिद्धाः? के न्यायाः केवलम् एतच्छास्त्रीयाः? इतरेषु शास्त्रेषु मीमांसान्यायानां सञ्चारः क्रमः कः? केवलं शास्त्रेषु एव न्यायानां सीमा निर्दिष्टो वा अथवा लोकेपि एतेषां न्यायानाम् उपादेयता अस्ति वा इति विचारः मया भवतां पुरः उपस्थाप्यते। जैमिनिमहर्षिणा प्रथमाध्यायस्य तृतीये पादे आकृत्यधिकरणस्य उपोद्घातरूपेण कश्चन विषयः उपस्थाप्यते, लोकवेदाधिकरणम् इति। अस्य अधिकरणस्य अयम् आशयः, न्यायाः लोकवेदसाधारण्येन व्युत्पाद्यन्ते। न्यायाः ये च शास्त्रीयाः न्यायाः, ये च लौकिकाः न्यायाः, तेषाम् इमे केवलं शास्त्रे एव प्रयोक्तव्याः, इमे केवलं लोके एव प्रयोक्तव्याः इति तु सामान्यतः अस्माभिः ज्ञातुम् अथवा परिच्छेत्तुं न शक्यते। लोकवेदसाधारण्येन न्यायाः व्युत्पाद्यन्ते। परन्तु यदा अस्माभिः एतेषां स्वरूपम् अवलोक्यते तदानीं केचन न्यायाः अत्यन्तं शास्त्रीयाः इति अस्माभिः तेषां विभागः कर्तुं शक्यते। तथा लोके तेषां समन्वयः कर्तुं न शक्यते इति नास्ति, परन्तु महता प्रयासेन कर्तव्यो भवति। ग्रहेकत्वाधिकरणम् इति किञ्चित् कश्चन शास्त्रीयः न्यायः। अत्र उद्देश्य विशेषणानाम् अविवक्षा इति तस्य न्यायस्य आशयः। परन्तु अयं न्यायः लोके कथं समन्वेतव्यः इति परिश्रमे क्रियमाणे तु समन्वेतुं शक्नुमः। न्यायस्य लोके अस्य समन्वयः कर्तुं शक्यते, नास्ति इति न। परन्तु प्राधान्येन अयं न्यायः शास्त्रीयः न्यायः। केचन न्यायाः अत्यन्तं लौकिकाः अपि भवन्ति, परन्तु लौकिकानां न्यायानां शास्त्रे समन्वयः सुकरः। काकदन्तपरीक्षणान्यायः इति कश्चन न्यायः भवति। काकदन्तपरीक्षणान्यायः। काकस्य कति वा दन्ताः, मेषस्याण्डं कियत् फलं, गर्दभे कति रोमाणि, ह्येषा मूर्खविचारणा इति समग्रः अयं श्लोकः। तत्र किमुच्यते, चतुर्थाध्याये कृत्वर्थपुरुषार्थयोर्जिज्ञासा इति यदा कृत्वर्थः कः पुरुषार्थः कः इति तयोर्जिज्ञासा क्रियते, तदानीं पूर्वपक्षी वक्ति काकदन्तपरीक्षणवत् निष्प्रयोजनं, प्रयोजनाभावः एव अत्र दृश्यते, प्रयोजनं नास्ति एतादृश कृत्वर्थपुरुषार्थविचारस्य, तस्मात् अयं विचारः नैव कर्तव्यः इति यदा पूर्वपक्षी प्रत्याख्याति तदानीम् इमं न्यायं तत्र सः उद्धरति। काकदन्तपरीक्षण न्यायवत्, परीक्षावत् इति। एवं क्रियमाणे सः तत्र किं वक्ति,
लोकवेदसाधारण्येन न्यायाः युत्पाद्यन्ते इत्यत्र इदं विनिगमकमस्ति। लोकावगमसामर्थ्यः शब्दः वेदेऽपि बोधकः इति। इमं विषयम् एव दृढीकर्तुं मीमांसाभाष्यकाराः भाष्यारम्भे इत्थम् आहुः। लोके येषु अर्थेषु प्रसिद्धानि पदानि सति संभवे तदर्थान्येव सूत्रेषु इत्यवगन्तव्यम्। नाध्याहारादिभिः येषाम् अर्थः परिकल्पनीयः परिभाषितव्यो वा। इतरथा वेदवाक्यानि व्याख्येयानि स्वपदार्थाश्च व्याख्येयाः इति प्रयत्नगौरवं प्रसज्येत इति। तस्मात् किम् अवगम्यते अस्माभिः? लोकवेद साधारण्येन अत्र न्यायाः युत्पाद्यन्ते। सम्प्रति मीमांसाशास्त्रे प्रतिपादिताः प्रसिद्धाः केचन न्यायाः मया निरूप्यन्ते। अनन्तरम् अन्ते मीमांसा न्यायम् आश्रित्य न्यायालयेन कथम् अत्यन्तं संदिग्धः विषयः परिहृतः, तत्र मीमांसा न्यायः कथं सहकारी आसीत् इति तमपि विषयम् अहम् उपस्थातुम् उत्सहे। तर्हि के भवन्ति मीमांसा न्यायाः? अत्र मीमांसा न्यायाः इत्येव तेषां प्रसिद्धिः कुतः इति चेत्, यदा अस्माभिः इदं शास्त्रम् आरम्भणीयम् इति, इदं मीमांसाशास्त्रम् आरम्भणीयम् इति प्रतिज्ञा क्रियते, अथातो धर्मजिज्ञासा इति सूत्रमुखेन, तदानीम् अत्र आक्षेपः क्रियते पूर्वपक्षिणा। वेदाः वेदार्थ प्रतिपादनार्थमेव सन्ति वेदाङ्गानि, तानि किमर्थं वेदार्थं निरूपयितुं न प्रभवन्ति? सत्सु वेदार्थ निरूपणपरेषु नैकेषु शास्त्रेषु इदं शास्त्रं किमर्थम् आरम्भणीयम् इति तत्र आक्षेपः क्रियते। तदानीम् एकः न्यायः तत्र उपस्थाप्यते, विश्वजिन्यायः इति प्रसिद्धोऽयं न्यायः। न्यायस्य अत्र अयं सन्दर्भः स्वाध्यायोऽध्येतव्यः इति जिज्ञासाधिकरणस्य विषयवाक्यं भवति। स्वाध्यायोऽध्येतव्यः इति अस्य जिज्ञासाधिकरणस्य विषयवाक्यम्। अथातो धर्मजिज्ञासा इति आदिमं सूत्रम्। अस्य सूत्रस्य यदा अस्माभिः विचारः क्रियते, व्याख्यानं क्रियते, अथ वेदाध्ययनानन्तरम् अधीतस्य वेदस्य दृष्टार्थरूप हेतोः धर्मजिज्ञासा कर्तव्या, धर्मविचारः कर्तव्यः इति विचारः क्रियते। तदानीम् अथ शब्दस्य लोके आनन्तर्यम् इत्यर्थः प्रसिद्धः। आनन्तर्यवचनोऽयम् अथ शब्दः, तस्य वेदाध्ययनानन्तरम् इति अर्थः कथं भवद्भिः संसाध्यते, कथं स्वीकर्तुं शक्यते इति सन्देहः तत्र उपस्थाप्यते। अनन्तरम् इत्यर्थस्तु लोकेपि प्रसिद्धः, अत्रापि स्वीकर्तुं शक्यते, परन्तु वेदाध्ययनानन्तरम् अधीतस्य वेदस्य दृष्टार्थरूप हेतोः धर्मविचारः कर्तव्यः इति तत्र अर्थः क्रियते। तर्हि तत्र अस्य अधिकरणस्य विषयवाक्यं भवति स्वाध्यायोऽध्येतव्यः इति अयम् अध्ययनविधिः इति कथ्यते। अस्य अध्ययनविधेः कः अर्थः इति चेत् स्वाध्यायः अध्येतव्यः। स्वाध्यायशब्दार्थः कः? स्वकुल गुरुपरम्परा प्राप्तः शाखावच्छिन्नः वेदः स्वाध्यायपदेन तत्र विवक्षितः। तादृशस्य वेदस्य अथवा तादृशी
या वेदशाखा भवति तस्याः अध्ययनं कर्तव्यम्। अध्ययनं नाम गुरुमुखोच्चारण शिष्य अनुच्चारणम् अध्ययनम् इत्युच्यते। एवं सति तत्र इदानीं विचारः क्रियते, अध्ययनं द्विविधं भवति। विशिष्य अध्ययनम् इत्यस्य वेदाध्ययनम् इत्येव अर्थः। तच्च अध्ययनं द्विविधं भवति। अर्थ अक्षरग्रहणात्मकम् अध्ययनम्, अर्थसहितम् अक्षरग्रहणात्मकम् अध्ययनम् इति। अध्ययनं केवलम् अक्षरग्रहणात्मकमपि भवति, अर्थसहित अक्षरग्रहणमपि अध्ययनपदेन उच्यते। तर्हि अत्र कः विवक्षितः अर्थः इति चेत् अत्र पूर्वपक्षी शङ्कते, अधीत्य स्नायात् इति एकं शास्त्रमस्ति। अधीत्य स्नायात्, अस्य वाक्यस्य कः अर्थः? वेदाध्ययनानन्तरं समावर्तनं कुर्यात्, गुरुकुलात् परावर्त्य समावर्तनं कुर्यात् इत्यर्थः अस्य वाक्यस्य। स्वाध्यायोऽध्येतव्यः इत्यस्य कः अर्थः? वेदाध्ययनानन्तरम् अर्थज्ञानं तेन उत्पन्नम् इत्यस्मात् कारणात्, तेन उपस्थितम् इत्यस्मात् कारणात् धर्मविचारः कर्तव्यः इति। उभयत्रापि वेदाध्ययनम् अपेक्षितं। समावर्तनं यदि चिकीर्षते तदानीमपि वेदाध्ययनम् अपेक्षितं। यदि विचारशास्त्राध्ययनम् इष्यते तदानीमपि वेदाध्ययनम् अपेक्षितं। वेदाध्ययनम् उभयोरपि सामान्यं, परन्तु भेदः सः भवति, यदि गुरुकुले स्थित्वा धर्मविचारः क्रियते, धर्मविचारशास्त्रस्य अध्ययनं क्रियते, तदानीं गुरुकुलात् परावर्त्य समावर्तनं कर्तुं न शक्यते। यदि गुरुकुलात् परावर्त्य समावर्तनं क्रियते तदानीं गुरुकुले स्थित्वा विचारशास्त्राध्ययनं न सम्भवति, परस्परं विरुद्धं भवति। तस्मादिदानीं किं कर्तव्यम्? गुरुकुले स्थित्वा वेदाध्ययनानन्तरं विचारशास्त्राध्ययनं, विचारशास्त्रं नाम धर्मविचारशास्त्रम्, इदं मीमांसाशास्त्रम् इत्यर्थः। इदं मीमांसाशास्त्रं तत्र स्थित्वा अस्माभिः आश्रियते, तत्र अध्ययनं विधीयते चेत् गुरुकुले स्थित्वा, तदानीं समावर्तनशास्त्रं बाधितं भवति। समावर्तनशास्त्रं बाध्यते चेत् शास्त्रविरोधः भवति। यदि समावर्तनशास्त्रम् अस्माभिः अनुष्ठेयं, तच्छास्त्रम् अस्माभिः प्रमाणीकर्तव्यम् इति यदा निश्चीयते तदानीम् अत्र विचारशास्त्राध्ययनं निरर्थकं भवति इति स्थितिः। तदानीं किम् उच्यते? तर्हि अध्ययनस्य फलं किम्? वेदाध्ययनं किमर्थम्? यद्यपि अध्ययनम्, अर्थज्ञानं, विचारशास्त्रं, तत्पश्चात् अनुष्ठानं, ततः अभीष्टफलसिद्धिः इति अत्र सरणि। केवलम् अक्षरग्रहणात्मकम् अध्ययनं कृतम्, अर्थज्ञानं न ज्ञातं, तर्हि अनुष्ठानं कर्तुं न शक्नोति सः। अनुष्ठानार्थम् अपेक्षितं यत् ज्ञानं तत् गुरुकुले स्थित्वा विचारशास्त्राध्ययनं यदि क्रियते तदानीमेव तत् जायते, नो चेत् न जायते। तस्मात् किं भवति? यदि अनुष्ठानं कर्तव्यम्, इष्टफलावाप्त्यर्थं किञ्चित् अस्माभिः अनुष्ठेयं, तदानीं तादृश अनुष्ठानोपयोगि अर्थज्ञानम् अपेक्षितम्। अर्थज्ञानं विचारशास्त्राधीनं, विचारशास्त्रं गुरुकुले स्थित्वा अध्ययनं क्रियते तदानीमेव भवति। तस्मात् इदानीं परस्परं द्वयोर्मध्ये विरोधो जायते इति पूर्वपक्षी आशंकते। एवं चेत् अक्षरग्रहणात्मकम् अध्ययनं, तस्य फलम् अर्थज्ञानमिति इदानीं स्वीकर्तुं न शक्यते। यतोहि तादृशम् अर्थज्ञानात्मकं विचारशास्त्राध्ययनम् अस्माभिः न क्रियते। तर्हि तदानीं किं कर्तव्यम्?
अस्य अध्ययनस्य फलं स्वर्गः इति स्वीक्रियताम्। अक्षरग्रहणात्मकम् अध्ययनं कृतं तस्य किं फलं? स्वर्गः फलम्। तर्हि एतादृशस्य अक्षरग्रहणात्मकस्य अध्ययनस्य स्वर्गरूपफलम् इति कथम् अस्माभिर्ज्ञातुं शक्यते इत्यत्र एकः न्यायः तत्र उपस्थाप्यते, विश्वजिन्यायः इति। विश्वजिन्यायेन अध्ययनस्य स्वर्गः फलं कल्प्यताम् इति विश्वजिन्यायः अत्र उपस्थापितः। सः विश्वजिन्यायः कः? विश्वजिन्यायस्य किं स्वरूपं, कः आकारः इति विचार्यमाणे भवन्तः वेदवाक्यानि शृण्वन्ति, जानन्ति। वेदवाक्यानि अथवा वैदिकानि कर्माणि त्रिविधानि विभक्तानि सन्ति, नित्यकर्माणि, नैमित्तिककर्माणि, काम्यकर्माणि चेति। नित्यनैमित्तिकयोर्विचारः अत्र न क्रियते सम्प्रति। कानि काम्यकर्माणि इति विचार्यमाणे यस्य यत्फलं प्राप्तव्यम् इति इच्छा भवति, अथवा येन यत् फलं प्राप्तव्यम् इति इच्छा भवति, तत् फलप्राप्त्यर्थं यश्च उपायः वेदेन उपदिष्टः, तत्र कमिपदसमभिव्याहारात् फलञ्च निर्दिष्टं, तादृशवाक्येन निर्दिष्टं कर्म काम्यं कर्म इत्युच्यते। यथा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकं वेदवचनं। तस्मात् इदं वाक्यं काम्यकर्मबोधकं वाक्यं। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति इदं वाक्यम्। अस्य वाक्यस्य कः अभिप्रायः? येन स्वर्गः प्राप्तव्यः इति इच्छा अस्ति, स्वर्गप्राप्तौ स्वर्गरूपफलप्राप्ते यः प्रवर्तते तस्य कः उपायः इति न ज्ञायते। प्राप्त्यर्थम् उपायस्तु वेदेन उपदिश्यते, ज्योतिष्टोमेन स्वर्गकामो यजेते इति। ज्योतिष्टोमाख्यो यागः स्वर्गरूपफलं प्रति साधनम्। तयोः यागफलयोर्मध्ये साध्यसाधनभावः अनेन वेदवाक्येन अत्र उपदिश्यते। तस्मात् इदं वाक्यं काम्यकर्म बोधकं वाक्यम् इत्युच्यते। स्वर्गकामः इति, कामः इति कमिपदघटितं पदम् इदं भवति, अथवा अस्माकं मीमांसकानां शक्तं पदम् इत्यस्मात् क्लेशः नास्ति। कमि कामः कामः इति यत् पदं तेन समभिव्याहृतं भवति स्वर्गकामः इति पदं। तस्मात् इदं वाक्यं काम्यकर्म बोधकं वाक्यम्। प्रायः अस्माभिः सर्वत्र अवलोक्यते एतादृशानि वाक्यानि फलप्राप्त्यर्थं साधनम् उपदिशन्ति। परन्तु किमस्ति, कानिचन तादृशानि वाक्यानि सन्ति तत्र फलपदनिर्देशो नास्ति, फलनिर्देशः तत्र नास्ति। यथा प्रसिद्धम् इदम् एव उदाहरणं भवति, विश्वजिता यजेत इति। यथा ज्योतिष्टोमेन स्वर्गकामो यजेत, अग्निहोत्रं जुहुयात् स्वर्गकामः, चित्रया यजेत पशुकामः, वायव्यं श्वेतमालभेत भूतिकामः, सौर्यं चरुं निर्वपेत ब्रह्मवर्चसकामः, दध्नेन्द्रियकामस्य जुहुयात् इत्यादीनि यानि वेदवाक्यानि तानि साध्यसाधनभाव बोधकानि भवन्ति। साध्यं किम्, साधनं किम् इति साध्यसाधनभावः साक्षात् तत्र निर्दिष्टः। तादृशफलं प्रति अयं यागः अथवा इदं कर्म साधनम्। तस्मात् तत्र अस्माकं कापि विप्रतिपत्तिर्न भवति। परन्तु यत्र सन्देहः भवति
कथं सन्देहः इति विचार्यमाणे विश्वजिता यजेत इति एकं वाक्यमस्ति। विश्वजित् पदं कर्मणः नामधेय समर्पकम्। इदं कर्म विश्वजिन् नामकं कर्म। यथा ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यत्र ज्योतिष्टोम पदम् अस्य कर्मणः नामधेयम्। ज्योतिष्टोम नाम्ना अथवा संज्ञकेन कर्मणा स्वर्गरूपं फलं सम्पादयेत् इति तत्र वाक्यार्थः वर्णयितुं शक्यते। परं विश्वजिता यजेत इत्यत्र कोऽपि फलनिर्देशः नास्ति। विश्वजिता यजेत, विश्वजिता किं? विश्वजित् इति साधननिर्देशः अस्ति। विश्वजिद्यागः अत्र साधनसमर्पकः, परन्तु साध्यं किम् इत्येव नास्ति। इदं तु वैदिकं वचनं, वेदवाक्यम्। अस्य वाक्यस्य सार्थक्यं यदि अस्माभिः सम्पादनीयं तदानीम् अत्रापि पुरुषस्य प्रवृत्तिः अस्माभिः सम्पादनीया एव भवति। अत्र विश्वजिता यजेत इत्यत्र विधिः श्रूयते। यजेत इत्यत्र विधिप्रत्ययस्तु श्रूयते। विधिप्रत्ययः किं करोति? पुरुषं प्रवर्तयति। विधिर्नाम प्रवर्तना। प्रवर्तनायाः किं कार्यं? प्रवृत्तिजनकत्वं। प्रवृत्तिस्तु जायते, परन्तु इदानीं प्रवृत्तिः किं निमित्ता भवति? फलनिमित्ता प्रवृत्तिः, फलविषयिणी भवति प्रवृत्तिः। यदि फलं न श्रूयते पुरुषस्य प्रवृत्तिर्न स्यात्। प्रयोजनमनुद्देश्य न मन्दोऽपि प्रवर्तते। यदि प्रयोजनसमर्पकं फलसमर्पकं वाक्यम् अत्र न स्यात् तर्हि तत्र पुरुषस्य प्रवृत्तिरेव न स्यात्। पुरुषस्य प्रवृत्तिः अवश्यम् अस्माभिः तत्र सम्पादनीया। कुतः? विधिप्रत्ययः श्रूयते। तादृशं सामर्थ्यम् अस्माभिः विधेः अन्यत्र दृष्टम्। एकत्र विधिः पुरुषं प्रवर्तयति, अपरत्र न प्रवर्तयति चेत् विधिवाक्यानाम् अप्रामाण्यम्। विधिवाक्यानाम् अप्रामाण्यं कदापि अस्माभिः शङ्कयितुं न शक्यते। स्वाध्यायविधिना तत्र प्रतिज्ञा एव कृता, सर्वोऽपि वेदः प्रयोजनवद् अर्थपर्यवसायी इति। यदि विधिप्रत्ययः श्रूयते पुरुषस्य प्रवृत्तिर्न भवेत् तदानीम् इदं वाक्यम् अप्रमाणं भवेत्। एकम् अप्रमाणं चेत् तद् इतरेषु तथात्वम् इति न्यायेन इतरेषामपि वेदवाक्यानां प्रामाण्यापत्तिः इति ताम् आपत्तिं दूरीकर्तुम् अत्र फलं कल्प्यते विश्वजिदादिषु। पुनः तत्र विचारः क्रियते, एकं फलं कल्पनीयं वा अनेकानि फलानि कल्पनीया वा इति। तद् मास्तु, परन्तु तत्र किं फलं कल्पनीयं? पुरुषप्रवृत्तिसिद्ध्यर्थं वेदप्रामाण्यम् अक्षुण्णतया संरक्षणार्थं किञ्चित् फलम् अत्र कल्पनीयं। तत् फलं किम् इति विचार्यमाणे सः स्वर्गः स्यात् सर्वान् प्रत्यविशिष्टत्वात् इति सूत्रेति भगवान् जैमिनि महर्षिः तत्र विश्वजिद्यागस्य फलं स्वर्गः एव स्यात् सर्वान् प्रत्यविशिष्टत्वात्। इह जन्मनि विद्यमानाः केऽपि स्वर्गः कीदृशः इति तु न जानन्ति। तस्मात् सर्वेषामपि स्वर्गप्राप्तौ इच्छा तु अस्ति, रागः सर्वेषामपि अस्ति। अन्यत् फलं यदि कल्पयामः, इदानीं विश्वजिद्यागस्य फलम् ऐश्वर्यम्, ऐश्वर्यकामः विश्वजिद्यागम् अनुतिष्ठेत् इति यदि वदामः तत्र ऐश्वर्यवतः प्रवृत्तिः न स्यात्। पुत्रकामः इति यदि तस्य फलं कल्प्यते तदानीं यश्च तादृशः पुत्री सः न प्रवर्तेत। तस्मात् सर्वान् प्रत्यविशिष्टत्वादिति सर्वेषां प्रति अविशेषः तत्र वर्तते इति कृत्वा, इत्युक्ते सर्वैरपि तत्र अभिलाषा क्रियते स्वर्गेषु। तस्मात् तादृश स्वर्गः विश्वजिद्यागस्य फलम् इति तत्र फलं कल्पितं विश्वजिता यजेत स्वर्गकामः इति। तादृशं न्यायम् आश्रित्य अत्र पूर्वपक्षी उपतिष्ठते अध्ययनं स्वर्गार्थं विश्वजिन्यायेन इति।
अयं विश्वजिन्यायः शास्त्रान्तरेष्वपि बहुत्र अस्माभिः दृश्यते। यदा नैयायिकाः मङ्गलवादं प्रतिपादयन्ति तदानीं किं मङ्गलं समाप्तिं प्रति कारणं वा अथवा अन्यद्वा इति विचार्यमाणे विश्वजिन्यायेन तत्र स्वर्गरूपफलम् इति तैः विश्वजिन्यायः तत्र उपस्थापितः। इमे मीमांसान्यायाः वेदान्तेषु भूरिशः अस्माभिरवलोक्यन्ते। व्यवहारे भाट्टनयाः इति कथयन्तः वेदान्तिनः विशिष्य अद्वैतवेदान्तिनस्तु मीमांसान्यायान् बहुत्र अधिकरणेषु व्यापारयन्ति, स्वीकुर्वन्ति, प्रतिपादयन्ति। अतः एतादृश न्याय मीमांसासम्बद्धाः न्यायाः अस्माभिः बहुत्र इतरेषु दर्शनेष्वपि अवलोक्यन्ते। अत्रैव अन्यः कश्चन न्यायः सिद्धान्तिना इदानीम् उपस्थाप्यते। दृष्टे संभवति सति अदृष्टकल्पनायाः अन्यायत्वात् इति। इदानीं पूर्वपक्षी किं वदति? अध्ययनस्य फलं स्वर्गः, तस्मात् तादृशं फलं प्राप्नोति, तस्मात् गुरुकुलात् परावर्त्य सः किं करोतु? सः समावर्तनमेव कुर्यात्, न तु गुरुकुले अवस्थाय विचारशास्त्राध्ययनं कुर्यात् इति। तदानीं सिद्धान्ती वदति एवं न, दृष्टे संभवति सति अदृष्टकल्पनायाः अन्यायत्वात्। यत्र इदानीं स्वर्गः अदृष्टं फलं, केनापि स्वर्गः अस्ति इति तु इह जन्मनि नैव दृष्टः, सः कल्पितः। तत्र प्रमाणं तु शास्त्रमेव। शास्त्रम् आश्रित्येव खलु अस्माभिः कल्पना कृता। तथापि तत्तु अदृष्टम्। अदृष्टं कदा कल्पनीयं? यत्र दृष्टं फलं नास्ति, न संभवति, तादृश्यां स्थितौ अदृष्टफलं कल्पनीयम्। अत्र दृष्टं फलं वर्तते। किमस्ति दृष्टं फलम्? अध्ययनस्य अर्थज्ञानरूप दृष्टं फलम् अस्ति इति कारणात् अध्ययनस्य विश्वजिन्यायेन स्वर्गाख्यं फलं कल्पयितुं न शक्यते। कुतः? यदा वेदाध्ययनं कृतम्, अधीतस्य वेदस्य किञ्चित् अर्थज्ञानं तेन प्राप्यत एव। तादृश प्रत्यक्षस्य अर्थज्ञानस्य सतः अप्रत्यक्षभूतम् अदृष्टं फलं कल्पयितुं न शक्यते, कल्पना न उचिता। तस्मात् दृष्टे संभवति सति अदृष्टकल्पनायाः अन्यायत्वात् इति अन्यः अपि न्यायः अत्र उपस्थापितः। एवं नष्टाश्वदग्धरतन्यायः, अयं न्यायस्तु लोकेपि प्रसिद्धः, शास्त्रेषु प्रसिद्धः। अस्य न्यायस्य सञ्चारः कुत्र क्रियते इति चेत् अर्थवादः इति वैदिकदेशः। यद्यपि मन्त्रब्राह्मणयोर्वेदनामधेयम् इति स्थूलरूपेण महर्षिभिः वेदविभागः प्रदर्शितः, परन्तु मीमांसकास्तावत् विधि अर्थवाद मंत्र नामधेय निषेधभेदात् वेदवाक्यानि पंचधा तस्य विभागं प्रदर्शयन्ति। वेदः पंचविधः अस्माकं, तत्र एकः भवति अर्थवादः इति। तस्य अर्थवादस्य प्रामाण्यम् अस्माभिः सम्पादनीयम्। विधेस्तु प्रामाण्यम् अस्ति। विधिविषये मया श्वः विषयः उपस्थाप्यते। विधेः स्वरूपं, विधेः प्रामाण्यं कथं, तस्य भेदाः के इति। प्रथमाध्यायस्य प्रथमपादे विधिविषयः चर्चितः, द्वितीये पादे अर्थवादः, विधि प्रामाण्यं कथम् इति निरूपणावसरे अयं न्यायस्तत्र प्रवर्तः। कः? नष्टाश्वदग्धरतन्यायः। लोके तु अस्य न्यायस्य तात्पर्यं भवन्तः जानन्ति। क्वचित् प्रस्थितौ द्वौ रथिनौ, कदाचित् अरण्ये किं जातं, दैवाद्वा मानुषाद्वा
एकस्य अश्वाः नष्टाः, अपरस्य रथो दग्धः। पूर्वं यतः प्रस्थितं तत्स्थानं पुनः प्राप्तव्यं, ततः बहु दूरं ते प्राप्ताः अथवा तौ प्राप्तौ। आगमन उपायः कः? एकः रथविहीनः, अपरस्तु अश्वहीनः। यदि स्वातन्त्र्येण तत्र आगन्तुम् इष्यते, एकोऽपि आगन्तुं न शक्नोति। तदानीं किं क्रियते? ताभ्याम् एकस्य रथे, यस्य रथः वर्तते तद् रथे अपरस्य ये अश्वाः सन्ति ते अश्वाः अत्र स्थाप्यन्ते। तेन किं भवति? तयोर्मनोरथः सिद्ध्यति। एकस्य अपरापेक्षा आकांक्षा यदा भवति, परस्परं तयोः एकवाक्यता यदा भवति, तदानीम् अयं न्यायः उपयुज्यते। नष्टाश्वदग्धरथन्यायः, पङ्गबन्धन्यायः इत्ययमपि तत्र भवति। अत्र अर्थवादादिकरणे एतेषाम् अस्य न्यायस्य समन्वयः कथम् इति यदि विविच्यते, विधिना इदं कर्म एतत् फलप्राप्तये कर्तव्यम् इति तु निर्दिश्यते। तत्सन्निधौ अर्थवादवाक्यान्यपि श्रुतानि। विधिवाक्यसन्निधौ, विधिसन्निधौ अर्थवादाः अपि श्रूयन्ते। यथा वायव्यं श्वेतमालभेत भूतिकामः इति प्रसिद्धं विधिवाक्यं। भूतिकामः यदि ऐश्वर्यं कश्चन प्राप्तुम् अभिलषति, तेन वायुदेवताकः यागः श्वेतद्रव्यकः अनुष्ठेयः इति तस्य वाक्यस्य अर्थः। तत्सन्निधौ इदं वाक्यं श्रूयते, वायुर्वै क्षेपिष्ठा देवता तेन भागदेन उपदीवति य एवैनं भूतिं गमयति इति। अयं भागः अर्थवादस्य, पूर्वतनः भागः विधिवाक्यम्। तत्र विधिः प्रवृत्तिं तु जनयति, विधिः पुरुषस्य प्रवृत्तिं तु जनयति, परन्तु तत्र प्रवृत्तौ शीघ्रसम्पादनार्थं, शीघ्रप्रवृत्तिसिद्ध्यर्थं किञ्चित् स्तुतिम् अपेक्षते विधिः। यदि स्तुतिबुद्धिर्भवति तदानीं प्रवृत्तौ शीघ्रता अस्माभिर्लोके दृश्यते। यद्यपि विधिना प्रवृत्तिस्तु भवति, तत्र निस्संशयं प्रवृत्तिस्तु अवश्यं भवति, परन्तु सा प्रवृत्तिः यथा शीघ्रं भवेत् तदर्थं किञ्चित् स्तुतिम् अपेक्षते विधिः। काञ्चन स्तुतिं स्वीकृत्य तेन किं भवति? प्रवृत्ति शीघ्रं जायते। अर्थवादाः अपि तादृश साध्यम् अपेक्षन्ते। कस्य उपकाराः मया सम्पादनीयाः इति उपकार्याकाङ्क्षा भवति अर्थवादस्य, आकाङ्क्षा भवति विधेः। इदानीं किं भवति? तयोर्मध्ये एकवाक्यता भवति। अर्थवादज्ञाप्य प्राशस्त्यज्ञानविशिष्टः विधिः तत्र पुरुषं फलोद्देशेन प्रवर्तयति इत्यर्थः सिद्ध्यति। एवं किं जायते? परस्पर आकाङ्क्षायां सत्यां तयोः यदा एकवाक्यता भवति, सा एकवाक्यता नष्टाश्वदग्धरथन्यायेन भवति। एवं प्रकरणनिरूपणावसरे प्रधानं किञ्चित् कर्म भवति, तत्सन्निधौ अङ्गानि कानिचन कर्माणि भवन्ति, प्रधानस्य अङ्गाकाङ्क्षा भवति, अङ्गानां प्रधानाकाङ्क्षा भवति, परस्पर अन्वयसिद्ध्यर्थं तदानीमपि नष्टाश्वदग्धरथन्यायेन तयोरेकवाक्यता भवति, तेन वाक्यार्थः सिद्ध्यति इत्यत्र अयं न्यायः प्रयुक्तः। एवं भूतं भव्याय कल्पते, भूतं भव्याय उपदिश्यते इति एकः लोकवेदसाधारणः न्यायः। यश्च जानाति स एव उपदेष्टुम् अर्हति, यश्च समर्थः
यत्कार्यं कर्तुं स एव तत्कार्यं कर्तुं शक्नोति। यश्च असमर्थः यश्च तत्कार्ये अज्ञानी सः तत्कार्यं कर्तुं न शक्नोति। तदानीम् अयं न्यायः उपयुज्यते। भूतं भव्याय उपदिश्यते। द्वितीयाध्याये भावार्थाधिकरणम् इति किञ्चित् अधिकरणं, तत्र फलं प्रति साधनं किं द्रव्यं वा उत यागो वा इति विचारे प्रवृत्ते यागस्तु साध्यः सोमादिद्रव्यं तु सिद्धं सिद्धं सत् साध्याय उपदिश्यते इत्यत्र पूर्वपक्षी इमं न्यायं तत्र उपस्थापयति। तत् कथं? यागः इतः परं साधनीयः, सोमद्रव्यं तु एतावता सिद्धं, तस्मात् सिद्धं सोमद्रव्यं फलं प्रति फलोत्पत्तौ साधनं भवितुमर्हति वा, अथवा साध्यः यः यागः सः पश्चात् जायमानस्य फलस्य किं कारणं साधनं भवितुमर्हति वा इति यदा विचारः क्रियते तदानीम् अयं न्यायः उपयुज्यते। न्यायः तत्र पूर्वपक्षिणा प्रयुज्यते, सिद्धं साध्याय उपदिश्यते इति। एवम् अनेके न्यायाः शास्त्रेषु प्रतिपादिताः। ग्रहेकत्वाधिकरणन्यायः, कपिञ्जलाधिकरणन्यायः, गुणेत्वन्यायकल्पना, उपक्रमाधिकरणन्यायः, असञ्जातविरोधित्वन्यायः, गुणमुख्यव्यतिक्रमन्यायः इति प्रत्येकम् अधिकरणमपि एकेन एकेन न्यायेन उपनिबद्धमिति। एते न्यायाः लोके वेदे च अवश्यम् उपकारकाः भवन्ति। एकं न्यायम् आश्रित्य यथा मया पूर्वमुक्तं न्यायालयेन कथं तत्र निर्णयः प्रदर्शितः, तत्र मीमांसा न्यायस्य कीदृशी भूमिका आसीदिति अहम् अत्र विवक्षुः। अतिदेशन्यायः इति एकः न्यायः। तन्न्यायं स्वीकृत्य अत्र समाधानं प्रदर्शितं न्यायाधीशैः। तर्हि अस्य न्यायस्य कः प्रसङ्गः? हरियाण राज्ये वा पंजाब राज्ये वा घटिता इयं घटना कस्मिन् राज्ये इति अहं निश्चप्रचं न जानामि। मध्ये अन्यतरस्मिन् राज्ये इयं घटना प्रवृत्ता इति मया श्रुतम्, अथवा इयं वार्ता मया श्रुता। तत्र किमस्ति, एकस्मिन् महाविद्यालये यदा प्रोन्नतिः कर्तव्या इति निश्चयः जातः तदानीं प्रोन्नतिविषये कश्चन सन्देहः तत्र उद्भूतः। कः सन्देहः? ये च अध्यापकाः भवन्ति तेषां प्रोन्नतिविषये नियमाः सन्ति। ये च अध्यापकाः भवन्ति अर्थात् टीचिंग स्टाफ इति आङ्ग्लभाषया यदुच्यते, तेषां प्रोन्नतिविषये यूजीसी संस्थायाः निर्दिष्टः नियमः वर्तते, तत्र क्लेशः नास्ति। परन्तु ये कार्यालयीयाः ये च अधिकारिणः भवन्ति, ये च उद्योगिनः भवन्ति, तेषां प्रोन्नतिविषये यूजीसी संस्थायाः निर्दिष्टः नियमः नास्ति। तेषां प्रोन्नतिः कथं सम्पादनीया इति तत्र महती विप्रतिपत्तिः, महान् क्लेशः तत्र उपस्थितः। कथं तेषां प्रोन्नतिः कर्तव्या इत्यत्र नियामकं प्रमाणमेव नोपलब्धम्। तदानीं किं जातम्? अयम् अतिदेशन्यायः तत्र स्वीकृतः। कः अतिदेशन्यायः इत्युक्ते प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशन्यायस्य स्वरूपम्। तत्र कर्मनिरूपणावसरे इयं व्यवस्था अस्ति, इयं प्रकृतिः, इयं विकृतिः इति। अयं यागः प्रकृतियागः, अयं यागः अथवा इयम् इष्टिः, इदं कर्म
विकृति विकृतियागः इति प्रसिद्धिः विभागः वर्तते शास्त्रेषु। यत्र सर्वेषाम् अङ्गानाम् उपदेशः सा प्रकृतिः, यत्र कतिपयानाम् अङ्गानाम् उपदेशः सा विकृतिः इति प्रकृतिविकृत्योर्लक्षणमपि ग्रन्थे प्रदर्शितम्। प्रधानानुष्ठानं फलं प्रति अपेक्षितं तथैव तत्सन्निधौ उपदिष्टानाम् अङ्गानामपि अनुष्ठानं तत्र अपेक्षितं भवति। अङ्गसहित प्रधान एव फलजनने समर्थः, न तु केवलं प्रधानस्य तादृशं सामर्थ्यं वर्तते, न केवलम् अङ्गानामपि तादृशं सामर्थ्यं वर्तते। केवलं प्रधानयागः एव फलं जनयितुं न समर्थः, केवलम् अङ्गयागाः एव फलं जनयितुं न समर्थाः। अङ्ग उपकृतः प्रधानः एव फलं जनयितुं समर्थः इत्यत्र शास्त्रं प्रमाणम्। इदानीं किं क्रियते? अतः यत्र सर्वेषाम् अङ्गानाम् उपदेशः भवति सा प्रकृतिः इत्युच्यते, यत्र कतिपयानाम् अङ्गानाम् उपदेशः भवति सा विकृतिः इत्युच्यते। क्लेशेनैव जातम्, तत्र कोऽपि क्लेशः नास्ति। यथा अत्रापि अध्यापकानां प्रोन्नतिस्तु नियमानुसारेणैव जाता कृता। तत्र या नियमावलिः तां नियमावलिम् आश्रित्य प्रोन्नतिः तत्र सम्पादिता, कोऽपि क्लेशः नास्ति। यदा विकृत्यनुष्ठानम् अस्माभिः क्रियते, विकृतौ सर्वेषाम् अङ्गानाम् उपदेशः नास्ति, तदानीं किं कर्तव्यम्? अत्र एकः न्यायः भवति, अतिदेशः न्यायः इति। अतिदेशन्यायः इति सः अतिदेशन्यायः किं कुरुते? प्रकृतिवद् विकृतिः कर्तव्या इति प्रकृतौ यान्यङ्गानि उपदिष्टानि तान्यङ्गानि विकृतावपि स्वीकर्तव्यानि इति अतिदेशं करोति प्रकृतिः, अतिदेशन्यायः। इदानीं विकृतौ कानिचन एव अङ्गानि उपदिष्टानि, केवलं तेषाम् उपदिष्टानाम् अङ्गानाम् अनुष्ठानेन निर्दिष्टं फलं नैव प्राप्यते। तदर्थं किं कर्तव्यं? सर्वेषाम् अङ्गानाम् अनुष्ठानम् अनिवार्यम्। सर्वाणि अङ्गानि तु नोपदिष्टानि। तदानीम् अतिदेशन्यायेन प्रकृतौ यान्यङ्गानि उपदिष्टानि तान्यङ्गानि विकृतौ अतिदेष्टव्यानि। तदानीं किं सिद्ध्यति? अपेक्षितानां सर्वेषामपि अङ्गानाम् अनुष्ठानं जायते, तेषाम् अनुष्ठानेन प्रधानोपकारः सिद्ध्यति, अङ्गैः उपकृतः प्रधानः फलं जनयितुं समर्थः भवति इति वाक्यार्थः पर्यवसन्नो भवति। एवम् अत्रापि प्रकृतौ यानि अङ्गानि उपदिष्टानि तानि यथा विकृतौ अतिदिश्यन्ते, तद्वत् अध्यापकानां प्रोन्नतिविषये यश्च नियमः यूजीसी संस्थया आविष्कृतः स एव नियमः अतिदेशन्यायेन कार्यालयेन कर्मचारिणामपि प्रोन्नतिविषये स्वीकर्तव्यः इति अतिदेशन्यायम् आश्रित्य न्यायालयेन तत्र नियमः प्रदर्शितः इति अस्माभिः श्रुतः। एवम् अन्येपि बहवः न्यायाः अन्यत्र न्यायालयेषु उपयुक्ताः, तान् न्यायान् आश्रित्य निर्णयः तत्र उपस्थापितः श्रावितः इति गुर्जरदेशेपि तादृशाः वृत्तान्ताः अस्माभिः पूर्वं बहु श्रुताः। एवम् एतेषां न्यायानाम् उपयोगेन, न्यायानां सञ्चारेण अस्माभिः शास्त्रीयाः अर्थाः दृढीकर्तुं शक्यन्ते, तेषां दार्ष्ट्यम् अथवा दार्ढ्यता सिद्ध्यति इति एतेषां न्यायानां महती उपादेयता अस्ति। विशिष्य व्याकरणे, वेदान्ते, न्याये, साहित्ये च इतरेषु बहुषु दर्शनेषु एते न्यायाः स्वीक्रियन्ते इति प्रतिपदं वयम् अवलोकयामः। तादृश न्यायाः अवश्यम् अस्माभिः शास्त्रीयविषयस्य स्पष्टता अवगमनार्थम् आद्रेयाः इति कथयन् गङ्गानाथझा परिसरस्य मान्याः निदेशकाः पूज्याः त्रिपाठिमहाभागाः अस्माकं ज्येष्ठाः भवन्ति। तेभ्यः भूयो भूयः अहं सन्दर्भेऽस्मिन् धन्यवादम् अर्पयामि।
ये च एतावत्पर्यन्तं श्रोतारः सन्ति, विद्यावारिधिकल्पाः, शास्त्रेषु कृतपरिश्रमाः विद्वांसः अथवा शोधच्छात्राः, तेभ्यः धन्यवादान् आविष्कृत्य सर्वेषां मङ्गलं कामयमानः अत्रैव अहम् उपसंहरामि।